भवन्तु सुखिनः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। ॐ द्यौः शान्ति, ॐ द्यौः शान्ति, अन्तरिक्षं शान्ति, पृथिवी शान्ति, आपः शान्ति, ओषधय शान्ति, वनस्पतय शान्ति, विश्वेदेवाः शान्ति, ब्रह्म शान्ति, सर्वं शान्ति, शान्तिरेव शान्ति, सा मां शान्तिरेधि। ॐ शान्ति शान्ति।